श्रीशारदा सुवक्षो जकुम्भां सुधापूर्णकुम्भां प्रसादावलम्बां प्रपुण्यावलम्बां सदास्येन्दुबिम्बां सदा, सदा नोष्ठबिम्बां भजे शारदाम्बामजस्रं मदम्बां कटाक्षे दयात्रां करे ज्ञानमुद्राम् कलाभिर्विनिद्रां कलापै सुभद्रां पुरस्त्रीं विनिद्रां पुरस्तुङ्गभद्रां भजे शरदाम्बामजस्रं मदम्बां ललामां कपालां लसद्गानलोलां स्वभक्त्यैकपालां यशश्वीकपोलां करे त्वक्षमालां कनत्प्रत्नलोलाम् भजे शारदाम्बा मजस्रं सुसीमन्तवेणीं दृशा निर्जितैणीं रमत्कीरवाणीं नमद्वज्रपाणीं सुधामन्थरास्यां मुदाचिन्त्यवेणीं भजे शारदाम्बा मजस्रं मदम्बां सुशान्तां सुदेहां दृशन्तां युगन्ते कचान्ताम् लसत्सल्लताङ्गीमनन्तामचिन्त्यां कृतापसैः सर्गपूर्वस्थितां तां भजे शारदाम्बामजस्रं मदम्बां तुरङ्गे तुरङ्गे मृगेन्द्रे खगेन्द्रे मराले मदेभे मोहोक्षेऽधिरूढां महत्यां नवम्यां सदा सामरूपाम् भजे शारदाम्बा मजस्रं मदम्बां ज्वलत्कान्तिवह्निं जगन्मोहनाङ्गीं भजन्मानसाम्भोज सुभ्रान्तभृगीं भजे शारदाम्ब मजस्रं मदम्बां लसन्मन्दहासप्रभावत्रचिह्नां चलच्चञ्चलचारुताटङ्ककर्णां भजे शारदाम्ब मजस्रं मदम्ब भजे शारदाम्ब मजस्रं